Chapter 1, Sloka 43. Doshairetaikulagnaanam. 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 Varnasankarakaihi. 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 Doshairetaikulagnaanam. वर्णसंकरकारकैः दोषैरेतैकुलग्नानां वर्णसंकरकारकैः दोषैरेतैकुलग्नानां वर्णसंकरकारकैः दोषैरेतैकुलग्नानां वर्णसंकरकारकैः दोषैरेतैकुलग्नानां वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः उत्साद्यन्ते जातिधर्माः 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 कुलधर्माश्च शाश्वताः दोषैरेतैकुलग्नानां वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.